श्रीदुर्गा त्रिजगन्माता श्रीमत्कैलासवासिनी हिमाचलगुहाकान्ता माणिक्यमणिमण्टप गिरिदुर्गा गौरहस्ता गणनाथवृताङ्गणा कल्पकारुण्यसंवीता मालती कुञ्जमन्दिरा धर्मसिंहासनारूढा ढाकिन्यादिसमाश्रिता शुद्धविद्याधरामश्चावधूटी निकरस्तुता चिन्तामणिशिलाक्लप्ता द्वारावणिगृहान्तरा कटाक्षवीक्षणापेक्षा कमलाक्षी सुराङ्गना लीलाभाषणसंलोला कमलासनवल्लभा यामलोपनिष्मन्त्रा विलपच्छुकपुङ्गवा दूर्वादलश्यामरूपा दुर्वारमदविह्वला नवकोरकसम्प्रश्रीकल्पकारुण्यकुन्तला वेणीकैतकबर्हांसु विजितस्मरपट्टसा कचसीमन्तरेखान्ता लम्बमाणिक्यलम्बिका पुष्पबाणशिरालीढा घनदम्बिल्लभूषणा फालचन्द्रकलाप्रान्ता सत्सुधा बिन्दुमौक्तिका चूणीकादम्बिनी श्लिष्टा चन्द्ररेखाललाटिका चन्द्रमण्डलसंयुक्ता भौमकुङ्कुमरेखिका केशाभ्रमुक्तकोदण्ड सदृग्भ्रूलतिकाञ्चिता मारचापलसच्छुभ्रा मृगनाभि विशेषका कर्णपूरितकल्हार काङ्क्षिता सङ्गवीक्षणा क्षीराशयोत्पलाकारा विलसत्कृष्णतारका नेत्रपङ्केरुहान्तस्था भ्रमद्भ्रमरतारका गरडावृत्तकल्लोला निमेषाञ्जनभासुरा तीक्षाग्रधारा प्रद्युम्नशस्त्रप्रत्यस्त्रभीक्षणा मुखचन्द्रसुधापूरा लुठन्मीनाभलोचना मौक्तिकावृत्तताटङ्का मण्डलद्वयमण्डिता कन्दर्पध्वजताकीना मकराङ्कितकुण्डला कर्णरत्नौघचिन्तार्का कमनीयमुखाम्बुजा कारुण्यस्यन्दिवदना गण्डमूलसुकुङ्कुमा ओष्ठबिम्बफलामोदा सुखतुण्डाभनासिका तिलचम्पकपुष्पश्री नासिकाभरणोज्ज्वला नासाचम्पकसंस्रस्ता मधुबिन्दुकमौक्तिका मुखपङ्कजकिञ्जल्का मुक्ताजालसुनासिका। सालुवेशमुखास्वादा लोलुपाधर पल्लवा रदनांश नटीरङ्गा प्रस्तावन पटाधरा। दन्तलक्ष्मी गृहद्वारा निहरां स्वदरच्छदा विद्रुमाधर बालार्का मिश्रस्मेरां सुकौमुदी। मन्त्रबीजाङ्कुराकारा द्विजावलि विराजिता सल्लापलक्ष्मी माङ्गल्या मौक्तिकस्रग्रदालया। ताम्बूलसारसौगन्धि सकलाम्नाय तालुका कर्णलक्ष्मी विलासार्धा मणिदर्पणगन्धभूः। कपोलमुकुराक्रान्ता कर्णताटङ्कदीधितिः मुखपद्मरजस्थूला हरिद्राचूर्णमण्डिता। गण्डादस्य प्रभासान्द्रा विजितश्रीविराजिता देशिकेशहृदयानन्दा सम्पच्चुबुकपेटिका। शरभाधीशसम्बन्धा माङ्गल्यमणिकं धर कस्तूरी पङ्कसञ्जाता गलनालमुखाम्बुज। लावण्याम्बोधिमध्यस्थ सिंहसन्निभकं धरा गलसिंहप्रसूतांसु मुक्तादामविराजिता। लावण्याम्बोधिमध्यस्थ सिंहसन्निभकं धरा गलसिंहप्रसूतांसु मुक्तादामविराजिता। मालती मल्लिका तुल्या भुजद्वय मनोहरा कनकाङ्गदकेयूर चेविनिर्जितभास्करा। व्रकोष्ठवलयाक्रान्ता परिवेशगृहद्युतिः वलयद्वयवैढूर्य ज्वालालीढकराम्बुजा। बाहुद्वयलताग्रस्था पल्लवाभकराङ्गुळी करपं केरुहभ्राम्या द्रविमण्डलकङ्कणा। अङ्गुली विद्रुमलता पर्वा स्वराङ्गुलीयका भाग्यप्रदकरान्तस्था सिंहचक्राङ्कमुद्रिका। करपद्मदलप्रान्ता भास्वद्रत्ननखाङ्कुरा रत्नग्रैवेयहारादि रमणीयकुचान्तरा। प्रालम्बिकौस्तुभमणि प्रभालिप्तस्तनान्तरा शरभाधीशनेत्रांसु कञ्चुकस्तनमण्डला। रतिविवाहकाला श्रीपूर्णकुम्भस्तनद्वया अनङ्गजीवनप्राणा मन्त्रकुम्भस्तनद्वया। मध्यवल्ली प्राच्यफलद्वया वक्षोजभासुरा। स्तनपर्वतपर्यन्त चित्रकुङ्कुमपत्रिका। भ्रमरालीढराजीवा कुट्मलस्तनचूचुका महाशरभहृद्रागा रक्तवस्त्रोत्तरीयका। अनौपम्यादिलावण्या पार्ष्णिभागाभिवन्दिता स्तनस्तवकरा राजा द्रोमवल्लिदलोदरा। कृष्णरोमावणी कृष्णा सप्तपत्रोदरच्छविः सौन्दर्यपूरसम्पूर्णा प्रवाहावर्तनाभिका। अनङ्गरसपूर्णाब्धितरङ्गा भवळित्रया सन्ध्यारुणां सुकौसुम्भा पटावृतकटीतटी। सप्तकिङ्किणिका चिञ्चिद्रत्नकान्तिकलापिनी मेखला दामसङ्कीर्णा मयूरावृतदीपिका। सुवर्णसूत्राकलिता सूक्ष्मरत्नाम्बराञ्चला वीरेश्वरानङ्गसरित्पुलिनी जगनस्थला। असादृश्यनितम्बा श्रीरम्यरम्भोरुकाण्डयुक् हल्लमल्लकनेत्राभा व्याप्तसन्धि मनोहरा। जानुमण्डलधिक्कारी राशिकूटतटीकटी मरतूणीरसङ्काश जङ्घाद्वितय सुन्दरी। गुल्पद्वितय सौभाग्या जिततालदलद्वयी द्विमणिर्मङ्गलाभाङ्घ्री युग्मनूपुरमण्डला। रणद्वलयसल्लपद्रत्नमालाभपादुका प्रपदात्मकशस्त्रौघा विलसद्धर्मपुस्तका। आधारकूर्मपृष्ठाभा पादपृष्ठविराजिता पादाङ्गुलिप्रभाजाला पराजितदिवाकरा। चक्रचामरमश्चाङ्का चरणस्थलपङ्कजा सुरेन्द्रकोटिमकुटी रत्नसङ्क्रान्तपादुका। अव्याजकरुणागुप्ता तनुरव्याजसुन्दरी शृङ्गाररससाम्राज पदपट्टाभिषेचिता। शिवा भवानी रुद्राणी शर्वाणी सर्वमङ्गला उमा कात्यायनी भद्रा पार्वती पावनाकृतिः। मृडानी चण्डिका माता रतिर्मङ्गलदेवता काली हैमवती वीरा कपाली शूलधारिणी। शरभा शाम्भवी माया तन्त्रा तन्त्रार्धरूपिणी तरुणा धर्मदा धर्मा तापसी तारकाकृतिः। हरा महेश्वरी मुग्धा हंसिनी हंसवाहना भाग्याबलकरी नित्या भक्तिगम्या भयापहा। मातङ्गी रसिका मत्ता मालिनी माल्यधारिणी मोहिनी मुदिता कृष्णा मुक्तिदा मोदहर्षिता। शृङ्गारी श्रीकरी सूरा जयिनी जयशृङ्खला सती तारात्मिका तन्वी तारनादा तटित्प्रभा। अपर्णा विजया नीली रजिता त्वपराजिता श्याम्करी रमणी रामा शैलेन्द्रतनया मही। बाला सरस्वती लक्ष्मी परमा परदेवता गायत्री रसिका विद्या गङ्गा गम्भीरवैभवा। देवी दाक्षायणी दक्षा दमनी दारुणप्रभा मारी मारकरी मृष्टा मन्त्रिणी मन्त्रविग्रहा। ज्वालामयी परारक्ता ज्वालाक्षी धूम्रलोचना वामा कुतूहला कुल्या कोमला कुट्मलस्थनी। दण्डिनी मुण्डिनी धीरा जयकन्या जयंकरी चामुण्डी चेण्डमुण्डेसी चेण्डमुण्डनिषूदिनी। भद्रकाली वह्निदुर्गा पालितामरसैनिका योगिनी गणसंवीता प्रबला हंसगामिनी। शुम्भासुरप्राणहन्त्री सूक्ष्मा शोभनविक्रमा निशुम्भवीर्यशमनी निर्निद्रा निरुपप्लवा। धर्मसिंहावृता माली नारसिंहाङ्गलोलुपा भुजाष्टकयुता तुङ्गा तुङ्गसिंहासनेश्वरी। राजराजेश्वरी ज्योत्स्ना राज्यसाम्राज्यदायिनी मन्त्रकेली सुकालापा महानीया महासेना। दुर्वारकरुणा सिन्धुर्धूमरा दुष्टनाशिनी वीरलक्ष्मी वीरपूजा वीरवेषमहोत्सवा। वनदुर्गा वह्निहस्ता वाञ्छितार्थप्रदायिनी वनमालिका च वाराही वागासारनिवासिनी। एकाकिन्येकसिंहस्था चैकदन्तप्रसूतिनी नृसिंहचर्मवसना निर्निरीक्ष्या निरङ्कुशा। नृपालवीर्या निर्वेगा नीचग्रामनिषूदिनी सुदर्शनास्त्रदर्पघ्नी सोमखण्डावतंसिका। पुलिन्दकुलसंसेव्या पुष्पदुर्दूरमालिका कुञ्जामणिरसन्माला। दुःखताटङ्कशोभिनी। मातङ्गमदसिन्धूरतिलका मधुवासिनी पुलिन्दिनीश्वरी श्यामा चलच्छेला कटिस्थला। बर्हावतंसधम्मिल्ला तमालश्यामलाकृतिः शत्रुसंहारशस्त्राङ्गा पाशकोदण्डधारिणी। कङ्काली नारसिंहाङ्गा रक्तपानसमुत्सका वसा मारिणी वाराही दंष्ट्रा प्रालम्बमालिका। सन्ध्यारुणजटाधारी कालमेघसमप्रभा चतुर्मुखशिरोमाला सर्पयज्ञोपवीतिनी। दक्षयज्ञानलध्वंसी दलिता वरदाम्बिका वीरभद्रा मोदकरी वीराटोपनिवारिणी। जलदुर्गा महामत्तमनुज प्राणभक्षिणी परमन्त्रदण्डिनी वह्निज्वालाकीर्णत्रिलोचना। शत्रुशल्यमया मेघनादा निर्विण्णदानवा राक्षसप्राणमदना वक्रदंष्ट्रा महोज्ज्वला। क्षुद्रग्रहापः क्षुद्रमन्त्रतन्त्रक्रियापः व्याघ्राजिनाम्बरधरा व्यालकङ्कणभूषणा। बलिपूजा प्रिया क्षुद्र पैशाचमदनाशिनी सम्मोहनास्त्रमन्त्रावा दानवौघ विनाशिनी। कामाक्रान्तमनोवृत्तिः कामकेलीकलारदा कर्पूरवीटिका प्रीता कामिनी जनमोहिनी। स्वप्नवती स्वप्नाभोगा ध्वंसीता किल दानव आकर्षणक्रियालोला चाश्रिताभीष्टदायिनी। ज्वालामुखा ज्वालनेत्रा ज्वालाङ्गा ज्वरनाशिनी शल्याकरी शल्यहन्त्री शल्यमन्त्रा चलाचला। चतुर्ध्याकुहरा रौद्री तापघ्नी तरुणासना दारिद्र्यशमनी क्षुद्रा व्याधिनी व्याधिनाशिनी। ब्रह्मरक्षोहरा ब्राह्मी गणहारी गणेश्वरी आवेशग्रहसंहारी हन्त्री मन्त्री हरिप्रिया। कृत्तिका कृत्तिहरणा गौरी गम्भीरमानसा युद्धप्रीता युद्धकारी योद्धगण्या युधिष्ठिरा। तुष्टिदा पुष्टिदा पुण्या भोगमोक्षफलप्रदा आपापा पापशमनी त्वरूपा रूपदारुणा। अन्नदा धनदा पूता त्वणिमादिफलप्रदा सिद्धिदा बुद्धिदा शूला शिष्टाचारपरायणा। आमाया ह्यमाराराध्या हंसमन्त्रा हलायुधा क्षामप्रध्वंसिनी क्षोभ्या शार्दूलासनवासिनी। सत्त्वरूपातमोहन्त्री सौम्या सारङ्गपावना द्विसहस्रकरा शुद्धा स्थूलसिंहा सुवासिनी। नारायणी महावीर्या नादबिन्द्वन्तरात्मिका षड्गुणा तत्त्वनिलया तत्त्वातीतामृतेश्वरी। सुरमूर्तिः सुराराध्या सुमुखा कालरूपिणी सन्ध्यारूपा कान्तिमती खेचरी भुवनेश्वरी। मूलप्रकृतिरव्यक्ता महामाया मनोन्मनी ज्येष्ठा वामा जगन्मूला सृष्टिसंहारकारणा। स्वतन्त्रा स्ववशा लोकभोगदा सुरनन्दिनी चित्रा चित्रकृतिश्चैव सचित्रवसनप्रिया। विशापः वेदमन्त्रा वेदविद्या विलासिनी कुण्डलीकन्दनिलया गुह्या गुह्यकवन्दिता। कालरात्रि कलानिष्ठा कौमारी काममोहिनी वस्यादिनी वरारोहा मन्दारुजनवत्सला। संज्वाला मालिनी शक्तिः सुराप्रीता सुवासिनी महिषासुरसंहारी मत्ता मातङ्गगामिनी। मदगन्धितमातङ्गा विद्युद्दामाभिसुन्दरी रक्तबीजासुरध्वंसी वीरापाणा सुरेक्षणी। महिषोत्तमसंरूढा मांसप्रेतायुधाञ्चला यशोवर्तिर्हेमकूटा तुङ्गशृङ्गनिकेतना। दासकल्पकसच्छाया सन्तानादिफलप्रदा आश्रिताभीष्टवरदा अखिलागमगोपिता। दारिद्र्यशैलदम्भोळी क्षुद्रपङ्कजचन्द्रिका रोगान्धकारचण्डांसुः पापद्रुमकुठारिका। भवाटवीदवावह्निः शत्रुतूलस्फुलिङ्गरुक् स्फोटकोरकमायूरी क्षुद्रप्राणनिवारिणी। अपस्मारं मृगव्याघ्री चित्तक्षोभविमोचनी क्षयमातङ्गपञ्चास्य कृच्छवर्गापहारिणी। पीनसश्वासकासघ्नी पिशाचोपाधिमोचिनी विवादशमनी लोकबाधा पञ्चकनाशिनी। अपवादहरा सेव्या सङ्ग्रामविजयप्रदा रक्तपित्तगणव्याधिहरा हरविमोहिनी। क्षुद्रशल्यमया दासकार्यारम्भसमुत्सुका कुष्ठगुल्पप्रमेहग्नि गूढशल्यविनाशिनी। भक्तिमत्प्राणसंहार्द्रा सुहृद्वंशाभिवर्धिका। उपास्या चाखिलं म्लेच्छ मदमानविमोचिनी। भैरवी भीषणा भीषा भिन्नरातिरणाञ्चला। व्यूहध्वंसी वीरहव्या वीर्यात्मा व्यूहरक्षका। महाराष्ट्र महासेना मांसासी माधवानुजा। व्याघ्रध्वज वज्रनखी वज्री व्याघ्रनिषूदिनी। खड्गिनी कन्यकावेशा कौमारी खड्गवासिनी। संग्रामवासी न्यन्तास्त्रा धीरा ज्यासायकासना। कोदण्डध्वनिकृतिः क्रुद्धा क्रूरदृष्टिभयानका। वीराग्रगामिनी दुष्टा सन्तुष्टा शत्रुभक्षिणी। सन्ध्याटवीचरा वित्तगोपना वित्तकृच्छला। कैटभासुरसंहारी काली कल्याणकोमली। नन्दिनी नन्दचरिता नरकालाय मोचना। मलयाचलशृङ्गस्था गन्धिनी सुरतालसा। कादम्बरी कान्तिमती कान्ता कादम्बरासना। मधुदानवविद्रावी मधुपा पाटलारुणा। रात्रिं चरा राक्षसघ्नी रम्या रात्रिसमर्चिता। शिवरात्रिमहापूज्या देवलोकविहारिणी। ध्यानादिकालसञ्जाप्या भक्तसन्तानभाग्यदा। मध्याह्नकालसन्तप्या जयसंहार शूलिनी। त्र्यम्बकमखध्वंसी त्रिपुरा त्रिपुरशूलिनी। रङ्गस्था रङ्गा सिन्धूरारुणशालिनी। सुन्दर्युपः सुन्दरी तु सूक्ष्म मोहनशूलिनी। अष्टमूर्तिः कलानाधा चाष्टहस्ता सुतप्रदा। अङ्गारगा गोपनाक्षी हंसासुरमदापहा। आपीनस्तनवम्राङ्गी हरिद्रालेपितस्तनी। इन्द्राक्षी हेमसङ्काशा हेमवस्त्राहरप्रिया। ईश्वरी त्वितिहासात्मा इति बाधा निवारिणी। उपास्या चोन्मदाकारा ह्युल्लङ्घितसुरापरा। ऊषरस्थलकासारा ह्युत्पल श्यामलाकृतिः। रुग्मयी सामसङ्गीता शुद्धा वैकल्पवल्लरी। सायन्तनहुतिर्दासा कामधेनुस्वरूपिणी। पञ्चदशाक्षरी मन्त्रा तारकावृतषोडश। ह्रींकारनिष्ठा ह्रींकारा हुंकारी दुरितापहा। षडङ्गा नवकोणस्था त्रिकोणा सर्वतोमुखी। सहस्रवदना पद्माशूलिनी सुरपालिनी। महाशूलधरा शक्तिः माता माहेन्द्रपूजिता। शूलदुर्गा शूलहरा शोभना चैव शूलिनी। श्रीशूलिनी जगद्बीजा मूलहुङ्कारशूलिनी प्रकाशा परमाकाशा भाविता वीरशूलिनी। नारसिंही महेन्द्राणी साल्वी शरभशूलिनी झुङ्कार्युतिमती चैव घोराधर्वण गोपिका। घोरघोराजपारागा प्रसूनां चितमालिका सुस्वरूपा सौहृदाढ्या लीलादाडिमपाटला। लयाचलं पटालीना कुङ्कुमारुणकं धरा इकाराध्या त्विलानाधा त्विलावृतजनामृता। ऐश्वर्यनिष्ठा हरिता हरितालसमप्रभा उद्दामालाजभोज्या च युक्ता युक्तभटान्विता। औश्चुकी जाणिमद्गम्या त्वखिलाण्डनिवासिनी हंसमुक्ता मणिश्रेणी हंसाख्या हासकारिणी। कलिदोषहरा क्षीरपायिनी विप्रपूजिता खड्वाङ्गस्था खड्गरूपा खं बीजाखरसूदना। आज्यपायिन्यस्थिमाला पार्थिवाराध्यबाहुका गम्भीरनाभिका सिद्धकिन्नरस्त्री समावृता। खड्गात्मिका घननिभा वैश्यार्च्यामाक्षिकप्रिया मकारवर्णा गम्भीरा शूद्रार्च्या चासनप्रिया। चतुर्थी पार्वणाराध्या मुक्तादावल्यरूपिणी छन्दोमयी भौमपूजा दुष्टशत्रुविनाशिनी। जननी चाष्टमी सेव्या क्रूरहोमसमान्विता झुङ्कारी नवमी पूज्या लाङ्गली कुसुमप्रिया। सदा चतुर्दशी पूज्या भक्तानां पुष्टिकारिणी ज्ञानगम्या दर्शपूज्या भ्रामरी रिपुमारिणी। सततं कल्पसंवेद्या कलिकालसुसंधिदा डम्भाकरा कल्पसिद्धा शल्यकौतुकवर्धिनी। ढाकृतिः कविवराराध्या सर्वसम्पत्प्रदायिका नवरात्रिदिनाराध्या राष्ट्रदा राष्ट्रवर्धिनी। पानासवमदध्वंसी मूलिका सिद्धिदायिनी फलप्रदा कुबेराढ्या पारिजातप्रसूनभाक्। बलिमन्त्रौघसंसिद्धा मन्त्रचिन्तनफलावहा भक्तिप्रिया भक्तिगम्या किङ्करा भगमालिनी। माधवी विपिनान्तस्था महती महिषमर्धिनी। यजुर्वेदगता सिंहा चक्रहस्ताम्बुजद्वया। राजसा राजमातङ्गी राकाचन्द्रनिभानना। राघवा राघवा राजा रमणीजनमध्यगा। वागीश्वरी वकुलमाल्या वाङ्मयी वारिता सुखा। शरभादीशवनिता चन्द्रमण्डलमध्यगा। षडध्वान्तरतारा च रक्तजुष्टाहुतापहा। तत्त्वज्ञानानन्दकलामयी सायुज्य साधना। कर्मसाधकसंलीना धनदर्शन सदा पदा। हुङ्कारिका स्थावरात्मा त्वमरीरास्य मोदना। लकारत्रयसम्भूता ललिता लक्षणार्चिता। लक्ष्यमूर्तिः सदा हासा प्रसादावासलोचना। नीलकण्ठी हरिद्रश्मिः सुखी गौरी च गोत्रजा। अपर्णा यक्षिणी यक्षा हरिद्रा हालिनी हली। ददाती चोन्मदा चोर्मीरसा विश्वम्भरा स्थिरा। पञ्चास्या पञ्चमी रागा भाग्ययोगात्मिकाम्बिका। गणिका चैव काली तु वीणाशोणारणात्मिका। रामदूती कलासिंही लज्जा धूमवती जडा। भृङ्गी सङ्गी सखी पीना स्नेहारोग्या मनस्विनी। रमणी मृडा दृढा ज्येष्ठा रमणीयमुनारता। मुसली कुण्ठिता मोटी चण्डा गणाबला। शुक्ला षष्ठी वशा ज्ञानी मालिनी लालका शची। मारीचन्द्र घृणी घोषा वीर्यक्रीडा रसावहा। नूत्ना सोमा महाराज्ञी गया यागाहुता प्रभा। दूता सुधाधनालीना पुष्टिर्मृष्टा सुधाकरा। करिणी कामिनी मुक्तामणि श्रेणी फणिखरा। तार्क्षी सूक्ष्मारताचार्या गौरिका गिरिजाङ्गना। इन्द्रजाला चेन्दुमुखी पिन्द्रोपेन्द्रादि संस्तुता। शिवदूती च गरळा शितिकण्ठकुटुम्बिनी। ज्वलन्ती ज्वलनाकारा ज्वाला जाज्वल्यदम्भदा। ज्वालाशया ज्वाला मणिर्ज्योतिषां गतिरेव हि। ज्योतिशास्त्रानुमेयात्मा ज्योतिषी ज्वलितोज्ज्वला। ज्योतिष्मती दुर्गवासी ज्योत्स्नाभाज्वलनार्चिता। लङ्कारी ललिता वासा ललिता ललिता। हितात्मिका। लङ्काधिपालास्य लोला लयभोगमयालया लावण्यशालिनी लोला लाङ्गला ललिताम्बिका। लाञ्छनालम्पटालङ्घ्या लघुलान्नवमुक्तिदा ललाटनेत्रा लज्जाढ्या लास्यरूपा मदाकरा। ज्वालाकृतिर्ज्वलद्बीजा ज्योतिर्मण्डलमध्यगा ज्योतिस्तम्भा ज्वलद्वीर्या ज्वलन्मात्रा ज्वलोत्पला। जुषिराजुम्पटा ज्योतिर्मालिका ज्योतिकास्मिता ज्वलद्वलयहस्ताब्जा ज्वलत्प्रज्वलकोज्ज्वला। ज्वालामाल्या जगज्ज्वाला ज्वलज्ज्वलगसृज्ज्वला लम्बीजा लोलिहासात्मा लीलाखिन्नालयापहा। लज्जावती लब्धपुत्री लाकिनी लोलकुण्डला लब्धभाग्या लब्धकामा लब्धधीर्लब्धमङ्गला। लब्धवीर्या लब्धधृता लाभालब्धविनाशिनी लसद्वस्त्रा लसत्पीठा लसन्माल्या लसप्रभा। शूलहस्ता शूलसेव्या शूलिनी शूलनाशिनी सुकृत्य सुमती शूर्पा शोभना शूर्पधारिणी। शूलहस्ता शूरचित्तस्था शूला शुक्लासुरार्चिता शुक्लपद्मासनारूढा शुक्लशुक्लाम्बरांशुका। सुकलालितहस्ताब्जा श्वेता सुकनुता शुभा ललिताक्षरमन्त्रस्था लिप्तकुङ्कुमभासुरा। लिपिरूपा लिप्तभस्मा लिप्तचन्दनपङ्किला लीलाभजनसंलोला लीलाकस्तूरिका द्रवा। ललिताम्बुजचक्रस्था लिख्या लिखितवैभवा नीलालका नीतिमती नीतिशास्त्रस्वरूपिणी। नीचघ्नी निष्कला नित्या नीलकण्ठप्रियाङ्गना निराशा निर्गुणातीता निर्मदा निरुपप्लवा। निर्नेता निर्मला निष्ठा निरङ्कुशपराक्रमा निर्भिन्नदानवबला निःशेषीकृतताटका। निरञ्जनकरा मन्त्री निर्विघ्नपदनाशिनी नित्यक्लिन्ना निराहारा नीली नीलाम्बराञ्चिता। निशाचरकुलध्वंसी नित्यानन्दपरम्परा निम्बप्रिया निरावेश निन्दितासुरसुन्दरी। निर्घोषा निगडाकृष्ट कृत्तिज्वालावृतां गणा निरसा नित्यकल्याणी। निरन्तरसुखप्रदा। निर्लोभा नीतिमत्प्रीता निर्विघ्ना निमिषापहा। दुम्बीजा दुष्टसंहारी दुर्मदा दुरितापहा। दुरुत्साह महावीर्या दुर्मेधोत्सवनाशिनी। दुर्मांसभक्षिणी दुष्टा दूरीकृत निशाचरा। दूती दुष्टग्रहमद दुम्बिनी दुर्बलरक्षकी। टङ्कारीष्टं मयिष्टं भाष्टं बीजाष्टाभकीलका। ग्रहेश्वरी ग्रहाराध्या ग्रहिणी रोगमोचिनी। ग्रहावेशकरी ग्राह्या ग्रहग्रामाभिरक्षिणी। ग्रामौषधमहावीर्या ग्राम्य सर्वभयापहा। ग्रहद्वेषी ग्रहारूढा ग्रामणी ग्रामदेवता। गृहीत ब्रह्ममुख्यास्त्र गृहीतायुधशक्तिधा। ग्रासमांसा गृहस्थार्च्य ग्रहभूतनिवारिणी। हम्भूता हलदृक्सेव्या हारहारिकुचाञ्चला। हर्षप्रदा हराराध्या हासनिं निशाचरा। हविर्भोक्त्री हरिद्राभा हरिता स्वाधिरोहिणी। हरित्पतिसमाराध्या हाला कृष्णसुरासुरा। हरितसुखवत्पाणिर्हयभेदाभिरक्षकी। हंसाक्षरी हंसबीजा हाहाकार हरासुगा। हय्यङ्गवीनहृद्वृत्तिर्हारीतां सुमणिद्युतिः। हुङ्कारात्मा हुता होम्या हुङ्कारालय नायिका। हुङ्कारपञ्जरसुका हुङ्कारकमलिन्दिरा। हुङ्कारचन्द्रिका ज्योत्स्ना हुङ्कारद्रुम मञ्जरी। हुङ्कारदीपिका ज्वाला हुङ्कारार्णवकौमुदी। हुं फट्करी हुं फट्युः हुङ्काराकारभास्करा। फट्कारी स्फाटिकाकारा स्फटिकाक्षरकराम्बुजा। फट्कीलकारी फण्णास्त्रा फट्कारा हि शिखामणिः। फट्कारसुमनो माध्वी फट्कारकमलेन्दिरा। फट्कारसौधशृङ्गस्था फट्काराद्वरदक्षिणा। फट्कारसुमनो माध्वी फट्कारकमलेन्दिरा। फट्कारसौधशृङ्गस्था फट्काराध्वरदक्षिणा। फट्कारसुक्तिकामूर्तिः फट्कारद्रुममञ्जरी। फट्कारवीरखड्गास्त्रा फट्कारतनुमध्यगा। फट्कारशिबिकारूढा फट्कारछत्रलाञ्छिता। फट्कारपीठनिलया फट्कारावृतमण्डला। लोकमण्डला। फट्कारकुञ्जरमदप्रवाहा फाललोचना फलासिनी फलकरी फलदानपरायणा। फट्कारास्त्रफलाकार फलन्ती फलवर्जिता स्वातन्त्र्यचरिता स्वस्था स्वप्नग्रहनिषूदिनी। स्वाधिष्ठानाम्बुजारूढा स्वयंभूता स्वरात्मिका स्वर्गाधिपा स्वर्णवर्णा स्वाहाकार स्वरूपिणी। स्वयंवरा स्वरारोहा स्वप्रकाशा स्वरप्रिया स्वचक्रराजनिलया स्वसैन्यविजयप्रदा। स्वप्रधाना स्वापकारी स्वकृताखिलवैभवा स्वैरिणी स्वेदशमनी स्वरूपजित मोहिनी। हानोपाधिविनिर्मुक्ता हानिरौघनिरासना हस्तिकुम्भद्वयकुचा हस्तिराजाधिरोहिणी। हयग्रीवसमाराध्या हस्तिकृत्तिप्रियाङ्गना हालीकृतस्वरकुला हानिवृद्धिविवर्जिता। हा हा हू हू मुखस्तुत्या हठदानितकृत्तिका हतासुरा हतद्वेषा हाटकाद्रिगुहागृहा। हल्लीनटनसन्तुष्टा हरिगह्वरवल्लभा हनुमद्गीतसङ्गीता हासिता हरिसोदरी। हकाराकन्दरा सिंही हकारकुसुमासवा हकारतटिनी पूरा हकारजलपङ्कजा। हकारयामिनी ज्योत्स्ना हकारकचितारसा हकारचक्रबालार्का हकारमरुदीधितिः। हकारवासराङ्गी च हकारगिरिनिर्झरा हकारमधुमाधुर्या हकाराश्रमतापसी। हकारमधुवासन्ती हकारस्वरकाकली हकारमन्त्रबीजार्णा हकारपटहध्वनिः। हकारनारीलावण्या हकारपरदेवता नमो वेदान्तरूपा च दुर्गादेवी नमो नमः। दुर्गादेवी नमो नमः। नमो भक्तानुकम्पातु दुर्गा श्रीपरदेवता। नमो नमो भगवती त्राहि मामपराधिनम्। नमो नमो भगवती त्राहि मामपराधिनम्। सर्वपापापहं मुख्यं सर्वमङ्गलदायकं सर्वसम्पत्करं पुण्यं सर्वमोक्षसुखप्रदम्। पठतां शृण्वतां चात्र पुत्रपौत्रप्रदं शुभम्। सहस्रनामकं श्रेष्ठं दुर्गायाः कामदं परम्। पठतां शृण्वतां चात्र पुत्रपौत्रप्रदं शुभम्। सहस्रनामकं श्रेष्ठं दुर्गायाः कामदं परम्। दुर्गायाः कामदं परम्।